ारायणाखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् अम्बतिरण्ड वल्सापहरणवुम् ब्रह्म गर्वशमनौ अन्यावतारनिगरेष्व निरीक्षितम् ते भूमादिरेगमभिवीक्ष्य तदा कमोक्षे ब्रह्मा परेचिदुमना स परोष भावम् निन्येदवल्स गणान् प्रविदत्य मायाम् वैसा नवी च विवशे पशुपोत्करे तान् आनेदुकाम इव दातृमथानुभर्ती त्वम्सामि भुक्तकवणो गदवांस्तदानीम् भुक्ताम् स्थिरोदिद रोज भव कुमारान् वल्सायिदस्तदनु गोबणायितस्त्वम् शिक्याधिबाण्डमुरलीकवलाधिरूपक प्रापद्विहृत्य विपिनेषु चिराय सायम् त्वम् माययाद बहुधा व्रज माय भूयस्त्वमेव पशुवल्सत बालरूपक गोरूपिणीभिरपि गो भवतु महीभिः आसादितोऽसि जीवम् हि कञ्चिदभिमानवशात् स्वकीयम् मत्वा तनूज इति रागबरम्

ब्रह्मात्मनोरभिमहान् युवयोर्विशेषः वर्षावदौ नव पुरातनवल्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृश प्रदिनवान् मगुडा ददाति भूषाञ्च दुर्बुजयुज सचलाम् बुधाबान् प्रत्येगमेव कमला परिलालिताङ्कान् भोगीन्द्र नयनाभिरामान् लीलानि मीलिदृश सनकादियोगी व्यासेवितान् कमल ददर्श नारायणकृतिम संज्ञतमाम् निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य दादा मायानिमग्नहृदयो विमुमोह यावद् एको बभूविद तदा नश्यन्मदे तदनु विश्वपदीम् मुहुस्त्वाम् नत्वा च नूदवदि समम् प्रमुदिदयि प्रविशन्निकेदम् वाटालयादिप विभो परिपाहिरोगाद् सर्वत्र गोविन्द नाम सङ्गीर्तनम् गोविन्दा गोविन्द नारायणा अखिल गुरो भगवन्नमस्ते हरे कृष्णा वायुरप्पा Narayana, Narayana, Narayana.